ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಇವತ್ತು ಕಾರ್ತಿಕ ಮಾಸದ ಗುರುವಾರ ಮತ್ತು ಇಂದು ವ್ಯತಿಪಾತ ಯೋಗವು ಬಂದಿದೆ ವ್ಯತಿಪಾತ ಯೋಗವು ಅಧಿಕ ಫಲವನ್ನು ಕೊಡುತ್ತದೆ ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಶ್ರೀ ಗುರು ದತ್ತಾತ್ರೇಯರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ದುರ್ಲಭ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ದತ್ತ ನಕ್ಷತ್ರ ಮಾಲಿಕಾ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಐದು ಸಾವಿರ ಪಟ್ಟು ಅಧಿಕ ಪುಣ್ಯ ಫಲ ದೊರೆಯುತ್ತದೆ ಗುರುಗಳ ಅಪಾರ ಆಶೀರ್ವಾದ ದೊರೆಯುತ್ತದೆ ಪಾಪಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ ದುಃಖನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಮನಸ್ಸಿಗೆ ಪ್ರಸನ್ನತೆ ದೊರೆಯುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ನರಗಳ ದೌರ್ಬಲ್ಯ ಇರುವವರು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಬಿಳಿ ತಾವರೆ ಹೂವನ್ನು ತೆಗೆದುಕೊಂಡು ಬಂದು ಅದರ ಎಸಳನ್ನು ತೆಗೆಯಿರಿ ನಂತರ ಇದನ್ನು ಜಜ್ಜಿಕೊಂಡು ಅದಕ್ಕೆ ಒಂದು ಚಮಚ ಸಕ್ಕರೆ ಹಾಗೂ ಎರಡು ಚಮಚ ಶುದ್ಧ ಜೇನುತುಪ್ಪವನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿ ಸೇವಿಸಿ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ನಮೋ ದತ್ತ ಗುರುಗಳೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ

भक्तानुग्रह कृन्नित्यं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यं पापता स्वात्मतत्त्वं च यदवे बहु भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुद्मुदमम् पापतापार्तिभञ्जनः कृन्नित्यं च यदवे बहु भक्तानुग्रह कृन्नित्यं पापता स्वात्मतत्त्वं च यदवे बहु भक्तानुग्रह कृन्नित्यं पापता स्वात्मतत्त्वं च यदवे बहु भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुत्मुतमम् पापतापार्तिभञ्जनः कृन्नित्यं च यदवे बहु भगवतानुग्रह कृन्निर्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भगवतानुग्रह कृन्निर्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुद्मुतमम् पापतापार्तिभञ्जनः कृन्नित्यं च यदवे बहु

भक्तानुग्रह कृन्नित्यं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यं पापता स्वात्मतत्त्वं च यदवे बहु भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुदमम् भक्वतानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुदमम् भक्तानुग्रह कृन्निद्रियं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्निद्रियं पापता स्वात्मतत्त्वं च यदवे बहु भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुद्मुतमम् पापतापार्तिभञ्जनः कृन्नित्यं च यदवे बहु भक्तानुग्रह कृन्निं पापता पार्थिभञ्जनः स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नियं पापता पार्थिभञ्जनः स्वात्मतत्त्वं च यदवे बहु भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुद्मुतमम् पापतापार्तिभञ्जनः कृन्नित्यं च यदवे बहु भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्निर्यं पापता पार्थिभञ्जनः च यदवे बहु

भक्तानुग्रह कृन्निर्य पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुतमम् भक्तानुग्रह कृन्निर्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुतमम् भक्तानुग्रह कृन्नियं पापता पार्थिभञ्जनः स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्निद्रियं पापता पार्थिभञ्जनः स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम्

भक्तानुग्रह कृन्नित्यं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुदमम् भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुदमम् भक्तानुग्रह कृन्निर्यं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्निर्यं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यम् पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यम् पापता स्वात्मतत्त्वं च यदवे बहु भक्तानुग्रह कृन्नियं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नियं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुतमम् भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुदमम्

भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुतमम् भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुतमम्

भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुत्मुतमम् पापतापार्तिभञ्जनः कृन्निद्रियं च यदवे बहु भक्तानुग्रह कृन्नित्यं पापता च यदवे बहुगर्वाप्तमुत्तमम् गर्वाप्तमुद्मुतमम् भक्तानुग्रह कृन्नित्यं च यदवे बहुगर्वाप्तमुत्तमम् भक्तानुग्रह कृन्नियं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नियं पापता पार्थिभञ्जनः च यदवे बहु

भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुद्मुतमम् पापतापार्तिभञ्जनः कृन्नित्यं च यदवे बहु भगवतानुग्रह कृन्निर्यं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भगवतानुग्रह कृन्निर्यं स्वात्मतत्त्वं च यदवे बहु

भगवतानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भगवतानुग्रह कृन्नियं पापता च यदवे बहु भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुत्मुतमम् पापतापार्तिभञ्जनः कृन्नित्यं च यदवे बहु

भक्तानुग्रह कृन्निद्रियं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्निद्रियं पापता स्वात्मतत्त्वं च यदवे बहु भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुद्मुतमम् पापतापार्तिभञ्जनः कृन्नित्यं च यदवे बहु भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नियं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्निजम् पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुतमम् भक्तानुग्रह कृन्नियम् पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुतमम् भगवतानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुदमम् भगवतानुग्रह कृन्नियं पापता च यदवे बहु भक्तानुग्रह कृन्नित्यम् पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यम् पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्निर्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुदमम् भक्तानुग्रह कृन्निर्यं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुद्मुदमम् भक्तानुग्रह कृन्नियं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नियं पापता स्वात्मतत्त्वं च यदवे बहु भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुद्मुतमम् पापतापार्तिभञ्जनः कृन्नित्यं च यदवे बहु भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यं पापता पार्थिभञ्जनः स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नित्यं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुद्मुदमम् भक्तानुग्रह कृन्नित्यं पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुद्मुदमम् भक्तानुग्रह कृन्निर्य पापता स्वात्मतत्त्वं च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्निर्यं पापता स्वात्मतत्त्वं च यदवे बहु

भक्तानुग्रह कृन्निजं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह कृन्नियं पापता पार्थिभञ्जनः च यदवे बहु गर्वाप्तमुत्मुतमम् भक्तानुग्रह पापतापार्तिभञ्जनः पापता च यदवे बहु गर्वाप्तमुद्मुतमम् पापतापार्तिभञ्जनः कृन्नित्यं च यदवे बहु